साल्वो भैष्मी विवाहे यदुबलविजितः चन्द्रचूडद्विमानम् विन्दन् सौभं समायी त्वयि वसति कुरून् त्वत्पुरीम् अभ्यभाङ्क्षीत् प्रद्युम्नस्तं निरुन्धन् निखिलयदुभटैः न्यग्रहीद्युग्रवीर्यं तस्यामात्यं द्युमन्तं व्यजनि च समरः सप्तविंशतिअहान्तः तावत्त्वं रामशाली त्वरितमुपगतः खण्डितप्रायसैन्यं सौभेशं तं न्यरुन्दाः स च किल गदया शार्घमभ्रंशयत्ते मायातातं व्यहिंसीदपि तव पुरतः तत्त्वयापि क्षणार्धं नाग्ना इत्याहुरेके तदिदमम मतं व्यास एव न्यषेदीत् क्षिप्त्वा सौभं गदाचूर्णितम् उदकनिदौ मङ्क्षुसाल्वेऽपि चक्रेण उत्कृत्ते दन्तवक्त्रः प्रसभमभिपतन् अभ्यमुञ्चद्गदां ते कौमोदक्याहतोऽसावपि सुकृतनिधिः शैद्यवत् प्रापदैक्यं सर्वेषामेव पूर्वं त्वयि धृतमनसां मोक्षणार्थो अवतारः त्वय्यायातेऽथ जाते किल कुरु सदसि द्यूतके संयतायाः क्रन्दन्त्या याज्ञसेन्याः सकरुणमकृताः शीलमालामनन्तात् अन्नान्तप्राप्तशर्वांशज मुनिचकित द्रौपदी चिन्तितोऽथ प्राप्तः शाकान्नमश्नन् मुनिगणमकृताः तृप्तिमन्तं वनान्ते युद्धोद्योगे तमन्त्रे मिलति सति वृतः फल्गुणेन त्वमेकः कौरव्ये दत्तसैन्यः करिपुरमगमो दौत्यकृत् पाण्डवार्थं भीष्मद्रोणादिमान्ये तव खलु वचने धिक्कृते कौरवेण व्यावृण्वन् विश्वरूपं मुनिसदसि पुरीं क्षोभयित्वा आगतो भूः जिष्णोस्त्वं कृष्ण सूतः खलु समरमुखे बन्धुगाते दयालुं खिन्नं तं वीक्ष्य वीरं किमिदमयि सखे नित्य एकोऽयमात्मा को वध्यः कोऽत्र हन्ता तदिह वदभियं प्रोज्य मय्यर्पितात्मा धर्म्यं युद्धं चरेति प्रकृतिमनयताः दर्शयन् विश्वरूपं भक्तोत्तंसेत भीष्मे तव धरणिभरक्षेपकृत्योकसक्ते नित्यं नित्यं विभिन्दति अवनिजभृदयुतं प्राप्तसादे च पार्थे निःशस्त्रत्वप्रतिज्ञां विजहदरिवरं धारयन् क्रोधशालीव
आधावन् प्राञ्जलिं तं नतशिरसि मथो वीक्ष्य मोदादपागाः युद्धे द्रोणस्य हस्तिस्थिररणभगदत्तेरितं वैष्णवास्त्रं वक्षस्याधत्त चक्रस्थगितरविमहाः प्रार्थयत् सिन्धुराजं नागास्त्रे कर्णमुक्ते क्षितिमवनमयन् केवलं कृत्तमौलिं तत्रापि पार्थं किमिव न हि भवान् पाण्डवानामकार्षीत् युद्धादौ तीर्थगामी स खलु हलधरो नैमिषक्षेत्रमृच्छन् अप्रत्युत्थाय सूतक्षयकृधतसुतं तत्पदे कल्पयित्वा यज्ञघ्नं वल्कलं पर्वणि परिदलयन् स्नाततीर्थोरणान्ते सम्प्राप्तो भीमदुर्योधनरणमशमं वीक्ष्य यातः पुरीं ते संसुप्तद्रौपदेयक्षपणहतधियं द्रौणिमेत्यत्वदुक्त्या तन्मुक्तं ब्राह्ममस्त्रं समहृतविजयो मौलिरत्नं च जह्रे उच्चित्यै पाण्डवानां पुनरपि च विशत् उत्तरागर्भमस्त्रे रक्षन् अङ्गुष्टमात्रः किल जठरमगाः चक्रपाणिर्विभो त्वं धर्मौघं धर्मसूनोरभिदधकिलं छन्दमृत्युः स भीष्मः त्वां पश्यन् भक्तिभूम्नैव हि सपदि ययौ निष्कलब्रह्मभूयं संयाज्याथाश्वमेधैः त्रिभिः अतिमहितैः धर्मजं पूर्वकामं सम्प्राप्तो द्वारकां त्वं पवनपुरपते पाहि मां सर्वरोगात् नारायण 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 नारायण